हरिः ओम् नमः सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अध्ययनम् इदानीं प्रचलत् अस्ति। प्रारम्भे वन्दनम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्य अस्य अध्ययनस्य पञ्चमः पाठः। पूर्वेषु पाठेषु मिलित्वा रघुवंशस्य आदिस्थाः 10 श्लोकाः अस्माभिः अधीताः। अन्तिमे श्लोके दशरथस्य मृत्युः जातः। शरीरत्यागमात्रेण शुद्धिलाभम् अमन्यत इति आशयः अस्माभिः दृष्टः। इदानीम् अग्रे पश्यामः। अग्रे विद्यमानाः 5 श्लोकाः अत्र मया स्थापिताः सन्ति। एतान् आदौ पठामि, तदनन्तरम् एतेषाम् अध्ययनं क्रमेण कुर्मः। विप्रोषितकुमारं तद्राज्यमस्तमितेश्वरम् रन्ध्रान्वेषणदक्षाणां द्विषाम् आमिषतां ययौ अथानाथाः प्रकृतयो मातृबन्धुनिवासिनं मौलैरानाययामासुर्भरतं स्तम्भिताश्रुभिः श्रुत्वा तथाविधं मृत्युं कैकेयी तनयः पितुः मातुर्न केवलं स्वस्याः श्रियोऽप्यासीत् पराङ्मुखः ससैन्यश्चान्वगाद्रामं दर्शितानाश्रमालयैः तस्य पश्यन् स सौमित्रे हृदश्रुर्वसति द्रुमान् चित्रकूटवनस्थं च कथितः स्वर्गतीर्गुरोः लक्ष्म्या निमन्त्रयाञ्चक्रे तमनुच्छिष्टसम्पदा। अत्र एतेषु सर्वेषु श्लोकेषु विशेषरूपेण कथाभागः कश्चन नास्ति। इत्युक्ते दशरथस्य मृत्योः अनन्तरं भरतः मातुलगृहे आसीत्। सः अयोध्यां प्रति आगतवान्। सर्वं वृत्तान्तं श्रुत्वा रामं द्रष्टुं वनं गतवान् इत्येव आशयः अत्र एतेषु सर्वेषु श्लोकेषु वर्तते। परन्तु श्लोकाः क्लिष्टाः सन्ति। केचन सूक्ष्माः व्याकरणांशाः अपि अत्र एतेषु श्लोकेषु वर्तन्ते। अतः किञ्चित् समयं स्वीकृत्य एतेषां शनैः अध्ययनं कुर्मः। रघुवंशस्य 12 सर्गस्य 11 अयं श्लोकः। विप्रोषितकुमारं तद् राज्यमस्तमितेश्वरम् रन्ध्रान्वेषणदक्षाणां द्विषामामिषतां ययौ। विशेषरूपेण अत्र कथाभागः न वर्तते, केवलं किञ्चित् वर्णनं कालिदासेन कृतमस्ति। अत्र राज्यस्य राजकुमारः वनं गतः, तदनन्तरं राज्यस्य राजा अपि इदानीं मृतः जातः। अस्यां स्थितौ तस्य राज्यस्य ये शत्रवः सन्ति ते अत्र अस्मिन् राज्ये अस्माकम् अधिकारः भवितुम् अर्हति वा, अत्र वयम् आक्रमणं कर्तुं शक्नुमः वा इति अचिन्तयन्, आक्रमणं केनापि न कृतं, केवलं ते अचिन्तयन् इति अत्र अस्मिन् श्लोके आशयः वर्तते। पदच्छेदं पश्यामः। विप्रोषितकुमारं तद् राज्यम् अस्तमितेश्वरं रन्ध्र अन्वेषण दक्षाणां समस्तपदमस्ति द्विषाम् आमिषतां ययौ। प्रत्येकं पादस्य अर्थं क्रमेण पश्यामः। सर्वप्रथमं तद् राज्यम्, समस्तपदं नास्ति, केवलं द्वौ शब्दौ अत्र। तद् राज्यम्, राज्यमिति नपुंसकलिङ्गशब्दः। तद् राज्यम् अयोध्या राज्यम् इत्युक्ते दशरथस्य राज्यम् इति आशयः। तद् राज्यं तस्य राज्यम् इति समस्तपदं कृत्वा अपि तद् राज्यम् इत्येव भवति, दशरथस्य राज्यम् इत्येव अर्थः। कथमपि वक्तुं शक्यते। कीदृशम् इदं राज्यं? तत्र विशेषणरूपेण द्वौ शब्दौ अत्र प्रयुक्तौ स्तः। सर्वप्रथमं तु विप्रोषितकुमारम् इदं राज्यं, तथा च अस्तमितेश्वरम् इदं राज्यम्। प्रथमायाम् एव पङ्क्तौ शब्दद्वयम् अत्र विशेषरूपेण स्तः। विप्रोषितकुमारम् अस्तमितेश्वरं च तद् राज्यम्। क्रमेण पश्यामः। विप्रोषितकुमारम्, विप्रोषितकुमारम् इत्युक्ते विप्रोषितः, विप्रोषितः इत्युक्ते प्रवासार्थं गतः। विप्रोषितः कुमारः यस्मात् तत्, तद् राज्यं यस्मात् कुमारः इत्युक्ते ज्येष्ठः राज्यपुत्रः राजकुमारः प्रवासार्थं गतः। विप्रोषितः इत्युक्ते प्रवासार्थं गतः। वि उपसर्गः
प्र उपसर्गः वस इति धातुः। अत्र पश्यन्तु, प्रवस इदानीं सम्यक् रूपेण अवगन्तुं शक्यते। प्रवासः इति आशयः। तत्र क्त प्रत्ययः विप्रोषितः इत्युक्ते प्रवासार्थं गतः, कुमारः इत्युक्ते राजकुमारः, युवराजः। अत्र राज्ये युवराजः न वर्तते, युवराजः प्रवासार्थं गतः, तादृशं राज्यं विप्रोषितकुमारं राज्यम्। इदानीं पश्यन्तु, शत्रवः कीदृशं चिन्तयन्ति? अस्मिन् राज्ये राजकुमारः नास्ति इति तेषां प्रथमं चिन्तनं। तद् चिन्तनम् अत्र कथं वर्णितमस्ति? विप्रोषितकुमारं राज्यम्। इदानीम् इतोपि ते किं चिन्तयन्ति? अस्य राज्यस्य राजा अपि नास्ति, सः मृतः जातः। सः विशेषः अत्र द्वितीयेन शब्देन निर्दिश्यते। पुनः कीदृशं राज्यम्? अस्तमितेश्वरं राज्यम्। अस्तमितः ईश्वरः यस्य सः। अस्तमितः इत्युक्ते नष्टः जातः, मृतः, दिवङ्गतः, अस्तङ्गतः, तादृशः ईश्वरः। ईश्वरः इत्युक्ते राजा, ईश्वरः इत्युक्ते स्वामी, प्रमुखः, राजा इति आशयः। राजा कीदृशः राजा? अस्तमितः, अस्तम इतः। सामान्यरूपेण अस्तङ्गतः इति सुपरिचितः शब्दः। सूर्यः अस्तङ्गतः इत्युक्ते सूर्यः इदानीं नास्ति, सः निर्गतवान् इति आशयः। तथैव अत्र अस्तम इतः इत्युक्ते इदानीं नास्ति, मृतः, नष्टः, अस्तङ्गतः इति आशयः। अस्तम इति अत्र अव्ययमस्ति। अस्तम इत्युक्ते नाशम् इति अत्र आशयः। इदम् अव्ययमस्ति। इतः इत्युक्ते गतः, इण इति धातोः क्त प्रत्ययान्तरूपम्। अतः अस्तमितः इत्युक्ते दिवङ्गतः, तद्राज्यं यस्य राजा दिवङ्गतः, यस्य राजा नष्टः जातः, तद्राज्यम् इत्युक्ते अस्तमितेश्वरं राज्यम् इत्युक्ते मृताधिपतिराज्यम्। अनेन प्रकारेण अत्र राज्यस्य वर्णनं बहु उचिताभ्यां द्वाभ्यां विशेषणाभ्यां कृतमस्ति। How to use the visheshanas is also a skill. Precise visheshanas in the precise context. विप्रोषितकुमारं राज्यं तथा च अस्तमितेश्वरं राज्यम्, अतः शत्रवः तादृशं चिन्तितवन्तः इति आशयः। पश्यामः, अस्य राज्यस्य किम् अभवत्? अन्ते क्रियापदमस्ति ययौ, अगच्छत्, नो चेत् प्राप्तवान् इति आशयः। या प्रापणि, याति, यातः, यान्ति इति धातुः, तस्य लिट् लकारस्य प्रथमपुरुष एकवचनम्। एते सर्वे शब्दाः प्रथमान्ताः सन्ति। राज्यम् इति नपुंसकलिङ्गे शब्दः। विप्रोषितकुमारं तद् राज्यम्, अस्तमितेश्वरं सर्वं प्रथमायां वर्तते। एतादृशं राज्यं ययौ प्राप्तवान्, अगच्छत्। किं प्राप्तवान्? द्विषाम् आमिषतां ययौ। द्विष इति षकारान्त पुल्लिङ्गः शब्दः, शत्रुः इति अर्थः। द्विट्, द्विषौ, द्विषः इति तस्य रूपाणि भवन्ति। प्रथमैकवचनस्य रूपं द्विट् इति भवति। षष्ठी बहुवचनस्य रूपं, टैपिङ्ग् मिस्टेक्, षष्ठी बहुवचनस्य रूपं द्विषां, द्विषः, द्विषोः, द्विषां, शत्रूणाम्। द्विषाम् इत्युक्ते शत्रूणाम्, आमिषताम् इत्युक्ते भोग्यवस्तुताम्। See beauty of the words. वयं किं वदामः? आक्रमणं कृतवन्तः, आक्रमणं कर्तुम् अचिन्तयन्। कालिदासः कथं प्रस्तौति? सः वदति इदं राज्यम् एतेषां द्विषां शत्रूणां भोग्यवस्तुतां प्राप्तम् इत्युक्ते that राज्य which was a terror amongst the neighbors or shatrus immediately got converted into a place where they can enjoy. In the sense, they can easily attack, capture the kingdom, and treat it in whatever way they want. भोग्यवस्तुतां ययौ। आमीषः इत्युक्ते भोग्यवस्तु। कथम् अयं शब्दः सिद्ध्यति? आमिष्यते इत्युक्ते भुज्यते। The one that is enjoyed is called आमिष। यस्य पदार्थस्य उपभोगार्थं प्रयोगः क्रियते, इदानीं तस्य राज्यस्य शत्रुभिः उपभोगार्थं प्रयोगः कर्तुं शक्यः आसीत् इति अत्र कालिदासस्य आशयः अस्ति।
यस्य पदार्थस्य उपभोगार्थं प्रयोगः क्रियते सः पदार्थः आमिषः। एतादृशाम् आमिषताम् इदं राज्यं ययौ। अयोध्या राज्यं शत्रूणां भोगवस्तु सदृशम् अभवत्। इत्युक्ते इदानीं शत्रवः तत्र आक्रमणस्य सज्जताम् अकुर्वन् इति आशयः। One more word is remaining. रन्ध्रान्वेषण दक्षाणाम्। षष्ठी बहुवचने अयं शब्दः, द्विषाम् इति अपि षष्ठी बहुवचने अस्ति, अतः द्विषाम् इत्यस्य विशेषणम्। कीदृशाः शत्रवः? What a beautiful adjective. रन्ध्रान्वेषण दक्षाः द्विषः। रन्ध्र इत्युक्ते छिद्रं, lacuna, a minute opportunity. So these shatrus, these enemies were looking for a minute opportunity to attack the kingdom. They were trying to find out what is a possible lacuna which can be exploited. Randhram ityukte chhidram, anveshanam ityukte gaveshanam, to find, search. Randhrasya anveshanam ityukte randhranveshanam, रन्ध्रान्वेषणे दक्षः इत्युक्ते रन्ध्रान्वेषण दक्षः। सो किंचित् छिद्रं, कश्चित् दोषः, उपभोगस्य अवकाशः वा कुत्रचित् वर्तते वा इति अन्वेषणे ये दक्षाः, ये सज्जाः, ये चतुराः, their full attention was on the fact कुत्रापि दोषः वर्तते वा, वयं तत्र आक्रमणं कर्तुं शक्नुमः वा, तस्य राज्यस्य उपभोगं स्वीकर्तुं शक्नुमः वा इति सर्वं चिन्तनम्, इति सर्वं प्लानिंग येषां मनसि आसीत्, तादृशाः एते रन्ध्रान्वेषणदक्षाः शत्रवः। आक्रमणस्य अवकाशं ये काङ्क्षन्ति ते शत्रवः, उपभोगस्य अवकाशस्य अन्वेषणे ये चतुराः शत्रवः, तेषां भोग्यवस्तु इव अयोध्या राज्यम् अभवत् इति आशयः। यथा मया उक्तं, कथावस्तु किमपि अत्र नास्ति, केवलं तत्र राज्यस्य वर्णनं कृतम् अस्ति। अन्वयं पश्यामः। तद् विप्रोषितकुमारम् अस्तमितेश्वरं राज्यं रन्ध्रान्वेषणदक्षाणां द्विषाम् आमिषतां ययौ। यस्मात् राज्यात् राजकुमारः निर्गतः आसीत्, तथा च यस्य राजा मृतः जातः आसीत्, तादृशं राज्यम् उपभोगस्य अवकाशस्य अन्वेषणे चतुराः ये शत्रवः, तेषां कृते भोग्यवस्तु इव अभवत्। इत्युक्ते ते शत्रवः अयोध्यां प्रति आक्रमणस्य सज्जतां प्रारभन्त इति आशयः। So this आक्रमणस्य सज्जतां प्रारभन्त is all reading between the lines. कालिदासेन अयं विषयः नोक्तः, सः केवलम् इदं वदति यत् तत् राज्यं भोग्यवस्तुसदृशम् अभवत्। पुस्तके दत्तः अर्थः, निर्गते कुमारे दिवंगते च दशरथे अयोध्या राज्यं छिद्रेषु स्वकार्यं सम्पादयितुं प्रवर्तमानानां शत्रूणां भोग्यवस्तु बभूव। Very beautiful word or phrase used over here. छिद्रेषु स्वकार्यं सम्पादयितुं। छिद्राणि दृश्यन्ते, दोषाः दृश्यन्ते चेत् immediately अग्रिमदिने attack भवति इति नास्ति। You can pervade that rajya through various means, through vyapara, or by bribing a few people, or by capturing a small part of that rajya. So by small means you can start capturing the kingdom. That's exactly what it is being told over here. छिद्रेषु स्वकार्यं सम्पादयितुं प्रवर्तमानानां शत्रूणां भोग्यवस्तु बभूव इति अत्र अस्य श्लोकस्य आशयः। अत्र अस्मितः ईश्वरः यस्य तत् इति भवति वा महोदय, यतः राज्यम् इत्यस्य विशेषणम् इत्यतः। अस्तमितेश्वर इति विशेषणमस्ति किल, अस्तमितेश्वरः इति पुल्लिङ्गे मया विग्रहः दर्शितः, स्त्रीलिङ्गे अपि विग्रहः दर्शयितुं शक्यते, नपुंसकलिङ्गे अपि दर्शयितुं शक्यते। ये विशेषणमस्ति किल, अस्तमितेश्वरः प्रदेशः, अस्तमितेश्वरः नगरी, अस्तमितेश्वरं राज्यं। विशेषणं खलु अत्र लिखितमस्ति न, कीदृशं राज्यम्, अस्तमितेश्वरं राज्यम्।
न विग्रहलेखनसमये कथञ्चिदपि लेखितुं शक्यते, तादृशं नास्ति। अस्तमितेश्वरः इति पुल्लिङ्गस्य भिन्नः विग्रहः, नपुंसकलिङ्गस्य भिन्नः विग्रहः इति नास्ति। इफ् यू वांट टू बी परफेक्ट टेक्निकली यू कैन से अस्तमितेश्वरम् इत्युक्ते अस्तमिता ईश्वरः यस्य तत् इति अपि वक्तुं शक्यते। अस्तु अस्तु अवगतम्। आमिषतां कीदृशं पदम् अत्र? द्वितीय एकवचनम् एव खलु आमिषतां द्वितीय एकवचनं तदेव उक्तम्। आमिषताम् इत्युक्ते भोग्यवस्तुतां व्ययौ। आमिष्यते कः धातुः भवते? आ उपसर्गपूर्वकः मिष इति धातुः मिष अत्र लिखितमस्ति खलु। आमिष्यते इति कर्मणि रूपमस्ति। आमिष्यते मिषति मीन्स् टु कन्ज्यूम् और टु एन्जाय्। आमिष्यते इति कर्मणि प्रयोगः इत्युक्ते तत्र कर्म यद् भुज्यते तत् आमिषम्। तत्र आमिषताम् इति द्वितीय एकवचनं। द्विषाम् इति षष्ठी बहुवचनम्, आमिषताम् इति द्वितीय एकवचनं। शत्रूणां भोगवस्तु सदृशम् अभवत् इति अर्थः। रघुवंशस्य 12 सर्गस्य 12 अयं श्लोकः। अथानाथा प्रकृतयो मातृबन्धुनिवासिनं मौलैरानाययामासुर्भरतं स्तम्भिताश्रुभिः। वेरी लोडेड श्लोका। इट हैज नो कथा वस्तु, विशेषः अर्थः नास्ति। श्लोकस्य अर्थः कः इति चेत् भरतं केचन जनाः आहूतवन्तः। इदानीं पिता मृतः, भ्राता वनङ्गतः, भरतः मातुलगृहे आसीत्, तं केचन जनाः मन्त्रिणः आहूतवन्तः, अत्र आगच्छतु इति ते उक्तवन्तः इति एव आशयः। परन्तु वाक्यरचना महती क्लिष्टा वर्तते, केचन व्याकरणविशेषाः अपि अत्र सन्ति। पश्यामः। आदौ पदच्छेदः। अथ अनाथाः प्रकृतयः मातृबन्धुनिवासिनं मौलैः आनाययामासुः। सन्धि अस्ति, मौलैरानाययामासुः, मौलैः आनाययामासुः भरतं स्तम्भिताश्रुभिः। सर्वप्रथमं क्रियापदम् आनाययामासुः इति क्रियापदम्। कथं पदपरिचयः? आ उपसर्गपूर्वकः नी इति धातुः। I will walk you through the steps. आ उपसर्गपूर्वकः नी, नी इत्युक्ते टु क्यारी। आ उपसर्गपूर्वकः नी इति धातुः आनयति इत्युक्ते टु ब्रिङ्ग्, कस्मात् अपि स्थलात् अत्र आनयति। सो भरता वास् ब्राट् इन् द किङ्ग्डम्। अमात्यः भरतम् आनयति इति आशयः। इदानीम् अस्य आनयति इति शब्दस्य निजन्तम् अत्र प्रयुक्तमस्ति। आनयति इति नोच्यते, आनाययति। आ उपसर्गपूर्वकः नी धातुः, तस्य णिच् आनाययति इत्युक्ते टु मेक् समवन ब्रिङ्ग्। सो फॉर एग्जाम्पल द मंत्री, he gives the order to some sevaka to bring Bharata. मंत्री आनाययति, सेवकः भरतम् आनयति, मन्त्रिः आनाययति। तस्य इदं लिट् लकारस्य रूपम् आनाययामासुः इति आशयः। बहुवचने अस्ति, अनेके मन्त्रिणः सन्ति, अतः आनाययामासुः। आनाययामास, आनाययामासतुः, आनाययामासुः। अनेके मन्त्रिणः भरतं सेवकस्य साहाय्येन मातुलगृहात् आनीतवन्तः इति आशयः। आनाययामासुः आ उपसर्गपूर्वकः नी धातुः णिच् प्रत्ययान्तः लिट् लकारस्य प्रथमपुरुष बहुवचनम् आगमयन्, आगमयाञ्चक्रुः। All these words are equally convoluted, परन्तु made somebody bring इति आशयः। कम् आनाययामासुः? भरतम् आनाययामासुः। अत्र शब्दः अस्ति भरतं। भरता वास् समन्ड, भरता वास् ब्राट्। अतः कैकेयी पुत्रम् इत्युक्ते भरतम् आनाययामासुः। भरतः तत्र अयोध्यायां नासीत्, तर्हि कुत्र आसीत्? मातुलगृहे आसीत्। अतः भरतस्य वर्णनं कथं क्रियते? कीदृशः भरतः? मातृबन्धुनिवासी भरतः। अत्र शब्दः अस्ति मातृबन्धुनिवासिनम्। यः भरतः
मातृबन्धुनिवासी आसीत् तं ते इत्युक्ते मन्त्रिणः आहूतवन्तः इत्युक्ते मातृबन्धुनिवासिनं भरतम् आनाययामासुः। मातृबन्धुनिवासिनं शब्दं पश्यामः। मातृ इत्युक्ते जननी, बन्धुः इत्युक्ते भ्राता, स्वजनः, स्वगोत्रः। सो मातुः बन्धुः मातुलः। मातृबन्धुनिवासिन् इत्युक्ते तत्र निवसति। मातृबन्धौ निवसति इति शीलमस्य इत्युक्ते यः प्रायेण मातृबन्धौ एव निवसति। भरता for the maximum time used to say in his matula grammar, अतः मातृबन्धौ निवसति इति शीलम् अस्य। ताच्छिल्यत्रणिनी प्रत्ययः अस्ति, you can keep the grammar part aside। मातृबन्धुनिवासिन् इति नकारान्तं प्रातिपदिकं मातृबन्धु निवस णिनि इति कश्चन कृत् प्रत्ययः तस्य द्वितीया एकवचनं, what I have written षष्ठी typing mistake, तस्य द्वितीया एकवचनं मातृबन्धुनिवासिनं। मातृबन्धुनिवासिनं भरतं ते आहूतवन्तः। अतः अत्र अस्य अंशस्य कः आशयः? यदा दशरथस्य मृत्युः जातः तदा भरतः स्वस्य मातुलस्य गृहे आसीत्। अतः तस्य कृते सन्देशं प्रेषयित्वा तं ते मन्त्रिणः आनाययामासुः इति सामान्यः आशयः। कः कः अंशः अत्र अस्माभिः दृष्टः? भरतं। कीदृशं भरतं? मातृबन्धुनिवासिनं भरतम् आनाययामासुः। इदानीं मया मन्त्रिणः आनाययामासु इति पुनः पुनः उक्तं, परन्तु अत्र अस्मिन् वाक्ये कर्ता कः अस्ति? मन्त्रिणः इति शब्दः अत्र कर्तृरूपेण न प्रयुक्तः, अपि तु कः शब्दः प्रयुक्तः इति चेत् अथ। अथ इस् जस्ट् वर्ड यूज्ड टू जॉइन द प्रीवियस श्लोका। सो अथ एंड दस इति आशयः। अनाथाः प्रकृतयः, अनाथाः प्रकृतयः भरतम् आनाययामासुः। अनाथाः इत्युक्ते स्वामी विरहिताः। न विद्यते नाथः, तेषां राजा इदानीं दिवङ्गतः, अतः राजा न विद्यते। तेषां राजा न विद्यते, येषां नाथः न विद्यते, ते अनाथाः स्वामी विरहितः। प्रकृतयः इत्युक्ते अमात्याः मन्त्रिणः इति आशयः। प्रकृतिः इति शब्दः मन्त्री अमात्यः इत्यस्मिन् अर्थे अपि प्रयुज्यते। तस्य प्रथमा बहुवचनं प्रकृतयः इत्युक्ते मन्त्रिणः। यदा राज्ञः मृत्युः जातः तदा राज्यं मन्त्रिणः च अनाथाः जाताः, अतः ते आनाययामासुः। कम आनाययामासुः? भरतम् आनाययामासुः। के आनाययामासुः? अनाथाः प्रकृतयः इत्युक्ते स्वामी विरहिणः मन्त्रिणः आनाययामासुः। इदानीं पश्यन्तु, अनाथाः प्रकृतयः इति अत्र प्रयोजककर्ता प्रेरणार्थकर्ता अस्ति। एते मन्त्रिणः स्वयं न आनीतवन्तः। They did not themselves go to the Matula Gruha and bring Bharata. They sent somebody. They gave orders. अतः एते प्रकृतयः आनयतु। कम आनयतु? भरतम् आनयतु इति आदेशं दत्त्वा तादृशार्थं कार्यार्थम् आनयनस्य कार्यार्थं कञ्चित् अप्रेषयन्, कञ्चित् न्ययोजयन् इति आशयः। अतः एते अनाथाः प्रकृतयः। I specifically written this. It is not the actual karta of anayati. That thing is going to come in a few minutes. एते प्रयोजककर्तारः सन्ति। एते आदेशं दत्त्वा आनयनस्य कार्यार्थं कञ्चित् न्ययोजयन् इति अत्र आशयः। कं न्ययोजयन्? एते अनाथाः प्रकृतयः आनयनस्य कार्यार्थं कं न्ययोजयन् इति चेत् मौलान् न्ययोजयन्। There is a word मौलैः over here. मौलान् न्ययोजयन् इति आशयः। मौल इत्युक्ते कुलीनः सचिवः। Very complex word, but it's used with a purpose. मूलाद् आगतः सः मौलः इति
व्याकरणरूपेण सिद्धिः दीयते। मूल इत्युक्ते कुलपरम्परा। अंडरस्टैंड दिस पॉइंट। एते मन्त्रिणः कमपि सेवकं न प्रेषितवन्तः। ये सेवकाः कुलपरम्परया आगतः इत्युक्ते द वन हु न्यू द एंटायर फैमिली हिस्ट्री, द वन हु कैन बी बिलीव्ड, द वन हु can properly do a task that is so close to the internal family matters, तादृशान् सेवकान् ते प्रेषितवन्तः। अतः ते सचिवाः ये कुलपरम्परया आगताः इत्युक्ते ते सचिवाः ये भरतस्य मातुलादीन् जानन्ति स्म। See, this is a closed family event. You don't want a sevak to go and just announce or do the work incorrectly. So, ये भरतस्य मातुलादीन् जानन्ति स्म, अतश्च ये विश्वासं कर्तुं योग्याः, ये भरतं गुप्तरूपेण आनेतुं शक्नुवन्ति, ते सर्वे मौलाः इति नाम्ना अत्र निर्दिष्टाः सन्ति। मूलाद् आगतः इत्युक्ते कुलपरम्परया आगतः। एतादृशान् मौलान् ते इत्युक्ते अमात्याः अप्रेषयन्। So you can consider two different groups of people, one group called Amatyas and other group called Sachivas. So ete Amatyaha ityukte mantrinaha kim krutavantaha? Ete Amatyaha maulan preshitavantaha. Maulanam sahayena chate bharatam anitavantaha इति आशयः। पुनरेकवारम् अत्र के शब्दाः अस्माभिः दृष्टाः तत् वदामि। अथ अनाथाः प्रकृतयः मौलैः मातृबन्धुनिवासिनं भरतम् आनाययामासुः इति अस्माभिः सम्पूर्णं दृष्टम्। अन्तिमः शब्दः अत्र अवशिष्टः अस्ति स्तम्भिताश्रुभिः। स्तम्भिताश्रुभिः इति तृतीया बहुवचनं, मौलैः इति अपि तृतीया बहुवचनं। मौलैः इत्यस्य विशेषणरूपेण प्रयुक्तः अयं शब्दः। कीदृशाः मौलाः? स्तम्भिताश्रवः मौलाः। दृश्यताम्। स्तम्भिताश्रव इत्युक्ते स्तम्भितानि अश्रूणि येषां ते स्तम्भिताश्रवः। एकवचनं स्तम्भिताश्रुः, साधुः साधु साधवः। स्तम्भिताश्रुः स्तम्भिताश्रु स्तम्भिताश्रवः। स्तम्भितानि इत्युक्ते स्टॉप्ड, अवरुद्धानि, हिंडर्ड। स्तंभ प्रतिपन्धे इति धातोः क्त प्रत्ययः। अश्रूणि इत्युक्ते नेत्रजलम्। सर्वे दुःखिनः आसन्, सर्वे अनाथाः एव आसन्, परन्तु एतैः मौलैः स्वस्य क्रन्दनं, स्वस्य अश्रूणि अवरुद्धानि आसन् इति आशयः। They did not cry or let their tears come out. They had full control on their emotions. तादृशाः एते मौलाः। किमर्थम् अश्रूणि अवरुद्धानि आसन्? प्रायेण राज्ये प्रवेशात् प्राक् राजा मृतः इति भरतः न अवगच्छेत् इति तेषां हेतुः स्यात्। If they directly go to the Matula grammar and they immediately tell Dasharatha is dead, Bharata might completely be emotional, lose his control. अतः प्रायेण दशरथः अत्यवस्थः अस्ति, झटिति आगच्छतु इति उक्त्वा भरतम् आनयतु इति अमात्यैः इति मन्त्रिभिः उक्तं स्यात्। यदा भरतः अयोध्याम् आगच्छेत् तदा अनन्तरम् इदानीं दशरथः दिवङ्गतः इति सः जानीयात् इति प्रायेण तेषाम् आशयः स्यात्। अतः राज्ये प्रवेशात् प्राक् वयमेव इदानीं क्रन्दामश्चेत् प्रायेण भरतः अवगन्तुं शक्नुयात्, तत् तथा मा भूत्। अतः तैः मौलैः स्वस्य क्रन्दनम् अवरुद्धम् आसीत्। राज्ये प्रवेशात् प्राक् राजाः मृतः इति भरतः न अवगच्छेत् इति प्रथमः हेतुः। द्वितीयः हेतुः कः? यदि अमात्याः एव क्रन्दन्ति तर्हि ते सर्वे शत्रवः, रन्ध्रान्वेक्षणदक्षाः द्विषः। ते प्रायेण राज्यस्य निर्बलताम् अवगच्छेयुः। राज्यस्य निर्बलताम् अवगम्य आक्रमणं कुर्युः
इत्युक्ते न कुर्युः अतः ते न अक्रन्दन्। यदि ते क्रन्दिष्यन्ति तर्हि राज्यस्य मन्त्रिणः एव हतबलाः जाताः, इदानीं राज्यस्य सैन्ये शक्तिः नास्ति इति किञ्चित् चिन्तयित्वा प्रायेण शत्रवः आक्रमणं करिष्यन्ति। ते तथा न कुर्वन्तु इति हेतुना। इत्युक्ते क्रन्दतः अमात्यां दृष्ट्वा एते शत्रवः राज्यस्य निर्बलताम् अवगम्य आक्रमणं न कुर्युः, अतः एते मौलाः न अक्रन्दन् इति आशयः। अतः अस्य सम्पूर्णस्य श्लोकस्य कः अर्थः? अनाथाः अमात्याः। Each of the words has one विशेषण। प्रकृतयः, कीदृशः प्रकृतयः? अनाथाः प्रकृतयः। इत्युक्ते अनाथाः अमात्याः। भरतं, कीदृशं भरतं? one विशेषण for each। कीदृशं भरतं? मातृबन्धुनिवासिनं भरतं। मातृबन्धुनिवासिनं भरतम् आनेतून् मौलैः, मौलान् प्रेषितवन्तः इति आशयः। कीदृशान् मौलान्? स्तम्भिताश्रून् मौलान्। स्तम्भिताश्रुभिः मौलैः इति पुनरेकवारं विशेषणविशेष्यम्। अनाथाः अमात्याः भरतम् आनीतुं तादृशान् मौलान् अप्रेषयन् यैः स्वस्य अश्रूणि अवरुद्धानि आसन् इति अत्र अस्य श्लोकस्य आशयः। इदानीम् अन्वयात् प्राक् कश्चन एकः व्याकरणविशेषः अस्माभिः द्रष्टव्यः। अत्र मौलैः इति तृतीया किमर्थमस्ति? सर्वत्र मया यदा उक्तं तदा मौलान् अप्रेषयन् इति द्वितीयया प्रयोगः मया कृतः। इदानीम् आनाययामासुः इत्यस्य योगे तृतीया विभक्तिः कथम् आगता तस्मिन् विषये किञ्चित् वदामि, शृण्वन्तु। आनाययामासुः इति निजन्तं क्रियापदमस्ति। अस्माभिः बहूनि निजन्तक्रियापदानि दृष्टानि, भवद्भिः अपि प्रयुक्तानि स्युः। गमयति, खादयति, क्रीडयति, लेखयति इति बहूनि क्रियापदानि सन्ति। यत्र निजन्तं क्रियापदं विद्यते तत्र कर्तृद्वयं विद्यते, द्वौ कर्तारौ स्तः। यथा पिता पुत्रेण पत्रं लेखयति इति वाक्यं वदामश्चेत् तत्र कर्तृद्वयमस्ति। पुत्रः यः स्वयं लेखनस्य कार्यं करोति सः शुद्धकर्ता इति नाम्ना ज्ञायते। पिता यः पुत्रेण लेखयति, he doesn't write himself but he makes somebody write, सः प्रयोजककर्ता इति नाम्ना ज्ञायते। यत्र यत्र निजन्तः प्रयोगः भवति तत्र तत्र क्रियां करोति सः शुद्धकर्ता, क्रियां कारयति सः प्रयोजककर्ता। इदानीम् अत्र पश्यामः आनाययामासुः, अत्र प्रयोजककर्ता कः? Who is making somebody else do the work? अनाथाः प्रकृतयः इति प्रयोजककर्ता। शुद्धकर्ता कः? Who is actually doing the work? स्तम्भिताश्रवः मौलाः इति शुद्धकर्ता। इदानीं शुद्धं वाक्यं यदि वदामः, फॉर एग्जाम्पल यू से पुत्रः पत्रं लिखति इति शुद्धं वाक्यमस्ति। पिता पुत्रेण पत्रं लेखयति इति निजन्तं वाक्यं। पुत्रः पत्रं लिखति इति शुद्धं वाक्यम्। अतः प्रयोजककर्तारं त्यक्त्वा केवलं शुद्धकर्ता सह शुद्धवाक्यं लिखामश्चेत्, शुद्धवाक्यं, डोंट कंफ्यूज दिस विथ शुद्ध वर्सेस अशुद्ध। देयर इज नथिंग लाइक शुद्ध वर्सेस अशुद्ध ओवर हियर। Shuddha is a technical term in grammar. In case of nijantas, when there are two kartas, the main karta, the karta who is doing the kriya, is called Shuddha karta. That's the technical term in grammar. Not to be confused with Shuddha versus Ashuddha. Nothing like that. अतः अत्र शुद्ध वाक्यम् इत्युक्ते तद् वाक्यं यत्र केवलं शुद्धकर्ता अस्ति तादृशं वाक्यं। स्तम्भिताश्रवः मौलाः भरतम् आनयन्। The shloka uses lit lakar, so I also used lit lakar. Aninyuhu, परन्तु अर्थावगमनार्थम् आनयन् इति आशयः। इदानीं केवलं निजन्तवाक्यं, we can only use the निजन्तकर्ता or the प्रयोजककर्ता without the शुद्धकर्ता. What we will say? अनाथाः प्रकृतयः. So instead of स्तम्भिताश्रवः मौलाः, अनाथाः प्रकृतयः भरतम्, इदानीं निजन्तप्रयोगः आनाययन्. Contrast the two statements. स्तम्भिताश्रवः मौलाः भरतम् आनयन्
अनाथाः प्रकृतयः भरतम् आनाययन्। लिट् लकारस्य प्रयोगं कर्तुम् इच्छामः चेत् आनिन्युः वर्सेस् आनाययामासुः. Now starts the complexity. In this Nijanta Vakya, if you want to add the Shuddha Karta, that is Stambhitashravah Maulaha, the grammar rule says that this Stambhitashravah Maulaha goes in the Tritiya. Asmin Nijanta Vakye Shuddha Kartuhu Tritiya Bhavati. Anathaha Prakrutayaha. So that's the Nijanta Vakyam. Anathaha Prakrutayaha स्तंभिताश्रुभिः मौलैः. तृतीयायां तस्य प्रयोगः क्रियते. स्तंभिताश्रुभिः मौलैः भरतम् आनाययामासुः. अत्र मया कश्चन व्याकरणविशेषः दत्तः अस्ति. ये इच्छन्ति तेषां कृते सामान्यरूपेण गत्यर्थकधातूनां विषये शुद्धकर्ता द्वितीयायां प्रयुज्यते. पिता पुत्रं गमयति इति वदामः, न हि पिता पुत्रेण गमयति. परन्तु विशेषरूपेण नी धातोः विषये अस्य निषेधः उक्तः अस्ति, अतः तत्र तृतीया भवति. अयं व्याकरणविशेषः. अत्र कः विषयः स्मर्तव्यः इति चेत् यत्र निजन्तवाक्यं प्रयुज्यते नी धातोः प्रयोगे तत्र शुद्धकर्तुः तृतीया भवति. अत एव अत्र अस्मिन् श्लोके मौलैः तथा च स्तम्भिताश्रुभिः इति तृतीयायां प्रयोगः कृतः अस्ति. पश्यामः, अन्वयं पश्यामः. अथ, as I mentioned, one visheshana for each of the three words. Atha anathaha prakrutayah stambhitashrubhi maulaihi matrubandhanivasinam bharatam anayayamasuhu. Remember this, stambhitashrubhi maulaihi is not karana karaka. It is karta only. It is a special karta called shuddha karta. Vakyam tu prayojaka vakyam asti. इत्युक्ते वाक्ये निजन्त प्रयोगः अस्ति. अतः प्रयोजकः कर्ता सः प्रथमायां, शुद्धः कर्ता तृतीयायां, सः अत्र शुद्धः कर्तः अस्ति. पिता पुत्रेण पत्रं लेखयति, प्रकृतयः मौलैः भरतम् आनाययामासुः इति आशयः. अर्थं पश्यामः. येषां राजा दिवङ्गतः तादृशः मन्त्रिणः मातुलगृहात् भरतम् आनेतुम् आप्तान् सचिवान् अप्रेषयन्. आप्त इत्युक्ते मौल इति आशयः, कुलीन इति आशयः. इन् देर् क्लोज्ड् सर्कल्. सचिवाः स्वस्य क्रन्दनम् अवरुन्धन्तः भरतम् आनयन्. पुस्तके दत्तः अर्थः अमात्याः आप्तैः सचिवैः मातुलगृहात् भरतम् आनाययामासुः इति अत्र 12 श्लोकस्य आशयः. महोदय, श्लोके प्रथमे पदे अवग्रहचिह्नस्य आवश्यकता अस्ति वा? आवश्यकता नास्ति. पुस्तके दत्तमस्ति, अतः मया अपि दत्तम्. आवश्यकता नास्ति. Avagraha is never required in Sanskrit. Even when you have that vane atra, you would say vanetra and you would give an avagraha. That's a typical place where most of your books give avagraha. It is purely a writing style. Vyakarana does not require an avagraha over there, and having an avagraha does not change the pronunciation. So it's not vanetra or something like that. It's vanetra. Whether you write avagraha or not, uchchara does not differ. अत्र स्तम्भितः इति ष्टभि धातु खलु? इति धातु अस्ति. ष्टभि. अस्तु. रघुवंशस्य 12 सर्गस्य 13 श्लोकः. श्रुत्वा तथाविधं मृत्युं कैकेयी तनयः पितुः मातुर्न केवलं स्वस्याः श्रियोऽप्यासीत् पराङ्मुखः. यदा भरतः इदं सर्वं श्रुतवान् सः स्वस्य मातरमपि त्यक्तवान्, राज्यमपि त्यक्तवान् इति आशयः. पराङ्मुखः, turned the face away. From whom? Matuhu, from his mother. Na kevalam matuhu, not just from his mother. Shriyaha api, from that Rajalakshmi also. Saralaha shlokaha. Shrutva tathavidham mrutyum Kaikeyi tanayaha pituhu matuhu na kevalam swasyaha Shriyaha api asit parangmukhaha.
कैकेयी तनयः आसीत् कर्ता तथा क्रियापदम् कैकेय्याः तनयः भरतः आसीत् तनयः इत्यस्य शब्दस्य व्युत्पत्तिमपि वदामि पुत्रः इति आशयः विस्तारयति इत्युक्ते तनोति कुलम् पुत्रः कुलं विस्तारयति इत्यस्मिन् अर्थे तनोति कुलं सः तनयः तनया अपि स्त्रीलिङ्गे विस्तारयति कुलं सा तनया विस्तारयति कुलं सः तनयः उभयथा प्रयोगः अस्ति तन इति धातोः कयन् इति उणादिप्रत्ययः तत्र स्थाप्यते अयं कैकेयीतनयः कथम् आसीत् पराङ्मुखः आसीत् पराक् मुखम यस्य सहा parak turned around he turned around from the sampatti from his mother iti ashayah parak mukham yasya saha vimukhah jatah mukham ityukte vadanam parak ityukte अन्यत्र स्थितं विरुद्ध दिशि स्थितं दूरस्थं प्रतिकूलम् इति आशयः पराक् इत्यत्र इदम् अव्ययं नास्ति पराच् इति प्रातिपदिकमस्ति चकारान्तं प्रातिपदिकं प्राच प्रत्यच उदच् इति कानिचन प्रातिपदिकानि प्रायेण भवद्भिः पठितानि स्युः तत्रैव इदं पराच् इति प्रातिपदिकं परा अंचति इति पराच् तस्य प्रथमैकवचनं पराक् यथा प्राक् इति भवति उदक् इति भवति प्रत्यक् इति भवति तथैव पराक् इति इत्युक्ते turned his face around विमुखः पराक् इत्युक्ते विरुद्ध दिशि मुखम् अस्य सः भरतः इत्युक्ते विमुखः भरतः इति आशयः भरतः त्यक्तवान् मातरमपि त्यक्तवान् लक्ष्मीमपि त्यक्तवान् he turned his face around from both of them ताभ्यां दूरे गतः इति आशयः कस्मात् विमुखः जातः the entire second pada न केवलं स्वस्याः मातुः अपितु श्रियः अपि अपितु इति अध्यार्यते तत्र श्लोके नास्ति न केवलं स्वस्याः मातुः अपितु श्रियः अपि आसीत् पराङ्मुखः अतः भरतः कस्मात् विमुखः जातः बिन्दुद्वयमुक्तं क्रमेण पश्यामः मातुः पराङ्मुखः जातः मातृ इति ऋकारान्त स्त्रीलिंग शब्दः तस्य पंचमी एकवचनम् अपादानत्वम् अस्ति अतः अत्र पंचमी प्रयोगः मातुः पराङ्मुखः मातृ शब्दस्य व्युत्पत्ति कथं दीयते माति गर्भं या सा माता the one who measures the garbha measures in the sense lets it grow in her body sa mata so mati garbham ya the reason I'm telling this vyutpatti is for you to understand how rich our language is and it is not at all random every word can be derived in a precise logical manner so mati garbham ya mati ityukte measures mati garbham ya sa mata sa janani ityukte कैकेयी तस्याः अपि सः पराङ्मुखः जातः इदानीं पश्यन्तु न केवलं स्वस्याः मातुः most of the books translate this incorrectly swasyaha matuh does not mean own mother understand this if you want to translate own mother it would be swasya matuh bharatasya swasya matuh if I want to say mama swasya pustakam mama swasya mata mama swasya pustika I will not say mama swasyaha pustika स्वस्य would go with bharata bharata iti pullinge asti atah swa iti api pullinge bhavet atah swasya iti bhavet therefore swasyaha matuh cannot mean his own mother almost every book messed it up all of them say swasyaha matuh means own mother which is not correct it doesn't fit grammatically तर्हि अत्र अन्वयः कथं भवति इति चेत् इट्स् एक्चुअली वेरी इजी पीपल शुड हैव अंडरस्टूड इट स्वामाता स्वशब्दस्य चत्वारः अर्थाः सन्ति स्वमज्ञातिधनाख्यायाम् इति सूत्रे चत्वारः अर्थाः उक्ताः सन्ति स्व इति शब्दस्य बान्धवः रिलेटिव्स इति एकः अर्थः धनम् इति द्वितीयः अर्थः
आत्मा, आत्मा इत्युक्ते सेल्फ, which is the meaning that I rejected just now. इति तृतीयः अर्थः। तथा च आत्मीय, beloved इति चतुर्थः अर्थः। something very close to yourself इति आशयः। अत्र आत्मीय इति अर्थः अस्ति। अत्र इदानीम् आत्मीय इति अर्थे कृते कीदृशी माता, आत्मीया माता, विशेषण विशेष्यभावः भवति। स्वामाता इत्युक्ते निजा माता, हिज ओन मदर। आत्मीय, बिलवेड मदर, माता आत्मीया आसीत्, तथापि सः पराङ्मुखः जातः इति आशयः। As I mentioned, आत्मा इति अर्थः अत्र न सम्भवति। स्वस्याः इति शब्दः स्त्रीलिङ्गे वर्तते। You will not say, a man will not say स्वस्याः something something. He will always say swasya, because swa has to be linked with the person himself. So स्वस्याः इति आत्मा इत्यस्मिन् अर्थे न प्रयुज्यते। स्वा इति मातुः इत्यस्य विशेषणं। स्वस्याः मातुः इत्युक्ते आत्मीयायाः मातुः, beloved mother। माता तस्य आत्मीया आसीत्, माता तस्य निजा आसीत्, परन्तु तस्याः अपि सः पराङ्मुखः जातः। सः प्रियां मातरं त्यक्तवान् इति आशयः। मातुः स्वस्याः पराङ्मुखः, न केवलं मातुः अपि श्रियः अपि। दिस इज इजी टू अंडरस्टैंड। श्री इत्यस्य पंचमी एकवचनं, रामे श्रीः न्यस्यताम्। दैट श्री, रामः नास्ति अतः भरतस्य पादयोः आगता, परन्तु तां श्रियं, राजलक्ष्मीं भरतः त्यक्तवान्। तस्याः अपि भरतः पराङ्मुखः जातः। In one of the later shlokas, there is a very beautiful varnana of this Shri. I mean, I can't resist, so I'll tell. Rama is going in the Vana and Sita is following him as if Lakshmi follows Rama, who left Lakshmi and went to the Vana. So that's the Shri over here. This Shri, Bharatena tasyaha svikaraha na krutaha, ataha Shriyah api tasyaha api saha parangmukhaha jataha, saha Rajalakshmim tyaktavan इति आशयः। कदा पराङ्मुखः जातः? श्रुत्वा तथाविधं मृत्युम्। पितुः मृत्युम्, so that all has to be connected. पितुः तथाविधं मृत्युं श्रुत्वा, केवलं मृत्युं श्रुत्वा इति न, तथाविधं, exactly as it happened. यदा भरतेन इदं श्रुतं, मम मातुः कारणात् इदं सर्वम् अभवत्, तदा सः मातरं त्यक्तवान्। अतः कदा पराङ्मुखः जातः? पितुः तथाविधं मृत्युं श्रुत्वा। पितुः इत्युक्ते जनकस्य। मातृशब्दस्य व्युत्पत्तिः मया दर्शिता, पितृशब्दस्य अपि दर्शयामि। पाति इत्युक्ते रक्षति, सः पिता। माति सा माता, पाति सः पिता। तस्य पितुः तथाविधं, तथाविधा अस्य, as it happened, without any masala being added or without anything being cut off. यथा सः मृत्युः जातः, यथा तत्सर्वं घटितं, येन प्रकारेण राजा अम्रियत, तत्सर्वं तथैव भरतेन श्रुतं। मृत्युः इत्युक्ते मरणं, श्रुत्वा इत्युक्ते ज्ञात्वा, अवगम्य, श्रवणं कृत्वा। यया रीत्या, येन कारणेन पितुः मृत्युः जातः, तत्सर्वं श्रुत्वा इत्युक्ते स्वस्य मातुः वरद्वयस्य कारणेन पिता अम्रियत, तस्यैव कारणेन अग्रजः अपि श्रीं त्यक्त्वा वनं गतः इति सर्वं यथा घटितं तथा श्रुत्वा, तथाविधं श्रुत्वा भरतः मातरं त्यक्तवान्, आत्मीयां मातरं, प्रियां मातरं त्यक्तवान्, राजलक्ष्मीं च अपि त्यक्तवान् इति आशयः। अन्वयं पश्यामः। पितुः तथाविधं मृत्युं श्रुत्वा कैकेयीतनयः न केवलं स्वस्याः मातुः अपि तु श्रियः अपि पराङ्मुखः आसीत्। सरलः अन्वयः। स्वस्य मातुः कारणात् पितुः मृत्युः जातः इति सर्वं वृत्तान्तं श्रुत्वा भरतः आत्मीयाः सत्याः अपि कैकेय्याः तथा च राजलक्ष्म्याः अपि त्यागम्
अकरोत्। भरतः पितुः मरणं ज्ञात्वा न तस्याः एव विमुखः अभवत्, परन्तु प्राप्तराज्यस्य अपि विमुखः अभवत्। तस्याः इत्युक्ते कैकेय्याः एव विमुखः न अभवत्, अपि तु प्राप्तराज्यस्य अपि विमुखः अभवत् इति अत्र पुस्तके दत्तः अर्थः वर्तते। महोदय अत्र परा इति दर्शितवान् खलु, तत्र परा इति कीदृशं पदं? प्रथम स्लैड् तः तत्र पराङ्मुखः इत्यस्य अत्र पराक् इति चकारान्तशब्दः अस्ति। चकारान्तपुल्लिङ्गशब्दः पराक्, पराक्, पराञ्चो, पराञ्चः, उदच् परा प्रत्यच्। अंचति इति दत्तवान् खलु, तत्र परा इति परा अंचति परा इति अव्ययमस्ति। परा इति अव्ययमस्ति। प्रातिलोम्यम् इति अर्थः दीयते, ऑपोजिट। ऑपोजिट इति अर्थः। ऑपोजिट गच्छति, परा इत्युक्ते ऑपोजिट इति अर्थः। परा इत्युक्ते विरुद्धं, विरुद्धं गोइंग गच्छति। टुवर्ड्स द ऑपोजिट डायरेक्शन। हाँ, गोइंग टुवर्ड्स, तदेव अर्थः, विरुद्धदिशि स्थितम्। तथाविधम् इति अव्ययीभावसमासः वा? तथाविधं, तथा विधा यस्य इति तथाविधम्। अव्ययीभाव इज नॉट, दिस इज नॉट एक्चुअली, बिकॉज तथाविधेन मृत्युना, तथाविधा यस्य इति तथाविधं बहुव्रीहि, दिस इज आई थिंक बहुव्रीहि, because अव्ययीभाव समास you never have vigraha with yasya and yesham and so on. The vigraha Exactly. over here is तथा विधा यस्य, so this But is for yatha we use an avyayibhava, right? Yatha यथा, bhagam. हाँ, तद् भिन्नम् अस्ति। यथा भागम् इत्युक्ते भागम् अनतिक्रम्य, अनतिक्रम्य इत्यस्य स्थाने यथा इति शब्दः विद्यते, परन्तु तथा इत्यस्य कृते तादृशम् अव्ययं नास्ति। परन्तु बहुव्रीहिः अस्ति चेत् अन्यपदार्थप्रधानः अस्ति खलु। हाँ, तथाविधं मृत्युम्, तथाविधः मृत्युः, तथाविधं मृत्युम्, द्वितीया एकवचन श्रुत्वा, तथाविधा कृतिः, तथाविधं फलं, तथाविधः मृत्युः इति त्रिषु लिङ्गेषु प्रयुज्यते।